శ్రియకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్థే శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే అస్మిన్ వర్తమానే వ్యావహారిక శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీభూమి నీలాసమేతస్య శ్రీ శ్రీనివాసస్వామినః కళ్యాణోత్సవం కర్మ అంగం మమ. గృహస్థులు వారి యొక్క గోత్రాలను మనసులో వారి పేర్లు, ధర్మపత్ని పేర్లు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి ప్రార్థనని స్వామివారికి విన్నవించుకోవాల్సింది. సహ కుటుంబానాం సహ పరివారాణాం సహ బాంధవానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్యాణం అభివృద్ధ్యర్థం ఉత్తరోత్తర కైంకర్యాణం అభివృద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామి కరుణ కటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం కళ్యాణోత్సవం ఆచార్యముఖేన అహం కారయిష్యే. సర్వం శ్రీనివాసార్పణమస్తు.
शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तिये यस्य दुर्दवक्त्राद्याः पार्षद्याः परक्षतं विघ्नं निघ्नन्ति सततं विश्वक्सेनन्दमाश्रये श्रौतस्मार्तादिकं कर्मनिखिलं येन सूत्रितं तस्मै समस्तवेदार्थविदे विखनसे नमः प्रतिस्मृतिनिधे पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तितकं शुद्धं वन्दे श्रीविघ्नोर्णवं प्राणानायम्याम् ओं भूः ओं भुवः ओं स्वः ओं महः ओं जनः ओं सत्यम् ओं दत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् देवो मा भोज्योतिरस अमृतं ब्रह्म भूर्भुवस्सुरम् अस्यां स्वदोऽस्य देवस्य भगवतो नारायणस्य पुरुषोत्तमस्य श्रीभूनीलासमेतस्य श्रीश्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिभरिस्नः सर्ववृत्तन्त्रविशुद्धत्वं शान्तत्वं सकपुण्यावाचकर्मरिष्ये ओं धारासप्तश्रीमांशेषु सरत्सरत्सर्वोर्देषु अपोविरह्णन् प्रतिपादेशे गुणोमृतागं तरगं कर्म इदमापशिवा शुधमा शान्ता शान्तमा शिवा शुधमा पूता पोतदमा पुण्या पुण्यदमा मेध्या मेध्यदमा मतां दरसाः पूता ब्रह्म पवित्रेण पूता सूर्यसरस्वती आपो वायुगं सर्वं विश्वा भूतान्यावः प्राणावावः पशवापो नमावो मृतमापः सम्राडापो विराडापः स्वराडापः छन्दाविश्यापो ज्योतिविश्यापो यजो विश्याप सत्यमाप सर्वा देवतापो भूर्भो स्वरापोम् अस्मिन् कुम्भेऽङ्गा सदिथ्नावाहयामि एतेषदम्बरणे सहस्रमिज्ञाः पाशाभिधाः पुत्रा तेभ्यो नन्द्रसुधाविष्णुर्विश्वे देवा मुञ्चन्तमतः स्वस्य वरुणमावाहयामि प्रियसमावाहयामि रक्तान्द्रमावाहयामि यादस्पतिमावाहयामि वरुणाय नमः वरुणस्येदमासनं वरुणाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनीं समर्पयामि एते प्रोतस्त्रोत्तराभरण उपवीतपुष्पगन्धदोपदीपालङ्कारार्थाः इमे अक्षताः सर्वोपचाराः सर्वतीर्थेरं पुण्यं पावनं सर्वकारणं विष्णुपादोद्धवं शुद्धं सर्वमङ्गलदायिना करिष्यमाणस्य निर्विघ्नेन समाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसमन्वितं ज्ञाप्तिं शृङ्गकेतं सुपुष्परथवाहनं पूर्वाषाढोद्भवं देवं दक्षिणां खमर्चेत् आग्नेयोऽस्माद्ददामहेत्ताश्चेदात्तं यतोत्सम्भो वैराजन्ते सुतन्निधत्तां प्रेष्यां देशाभुदानामनादिः या मे स्थान् दन्दान् दातु ओं भूः पद्माकारण्डले विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तत्पत्नीं सूत्रहतीमावाहयामि वामे जयामावाहयामि तत्पत्नी विश्वक्सेनस्येदमासनं विश्वक्सेनाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनीं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि विश्वक्सेन स्मृता राजा भगवान् सर्वकर्मणा ज्ञानभासेता कर्मणान् विघ्नशान्ते आरम्भे कर्मणान् पुष्टे विज्ञानान् परसमाप्य कुर्यात् सविर्वारस्य विश्वक्सेनस्य पूजनं भगवद्भिरनुज्ञातः पुण्यः पुण्याहं वाजयिष्ये ओं वाचतां सुपुण्याहं करोमि कुरुष्व स्वस्य प्रोक्षतम् अस्तु प्रजापति प्रेतां भगवान् प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु पापान् वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि ओं मतो देवाः वन्दनतो विष्णुचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रयधानदेवदं समूढमस्वागं सरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः अतः धर्माणि धारयन्ये विष्णोः कर्माणि पश्येतो आवृतानि वस्तुसे इन्द्रस्य जसखाः तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः दिवि वचक्षुराततं तद्व्यप्रासो वन्यवोजार्ध्रवागं दत्सविन्दते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणशस्त्रस्य द्रविणोदा शरीरस्य सदे द्रविणोदा वीरविषण्णो द्रविणोधारास्ते दीर्घमायुः यत्पुण्यं नक्षत्रं दद्दत्कुर्वीतपविषम् यदा वै सूर्य भजति अथ नक्षत्रं नयति यावत् तत् सूर्यो गच्छेति यत्तद् हन्यं पश्येति तावत् कृतयत्कारी स्यात् पुण्याः यव कुरुते ओं भूः अतिविरोक्तष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिवेशना श्रोतन्त्रविशुद्धत्वं शान्तत्वं स पुण्यावाचमणि पुण्यां भ्रवन्तोः भ्रवन्तु पुण्यां कर्मणोऽस्तु कर्मण पुण्यां भ्रवन्तोः भ्रवन्तु पुण्यां कर्मणोऽस्तु कर्मण पुण्यां भ्रवन्तोः भ्रवन्तु पुण्याहं कर्मणोऽस्तु स्वस्तिरेन्द्रोर्धस्वास्तिनः पूषा श्वेदाः स्वस्तिनस्तार्क्ष्वारिष्ठेमि स्वस्तिनः बृहस्पतिर्ददातु ओं भूः
अद्य पूर्वोक्तन विशेषमिष्टायामस्यां श्रीदेवतो नारायणस्य शेषपदेशात्मस्य श्रीभुवनीलासमेत श्री श्रीनिवासस्वामिनः वैवाहिकोत्सर्माङ्गं स्थण्डिलपरिविस्नाश्रोत्तम दर्शान्तत्वं सह पुण्यावाचरुणि स्वस्तिं ब्रह्मतो अभ्रन्तो कर्मणे स्वस्ति कर्मणा स्वस्तिं ब्रह्मतो अभ्रन्तो कर्मणे स्वस्ति कर्मणा स्वस्तिं ब्रह्मतो अभ्रन्तो कर्मणे स्वस्ति वृद्ध्यास्माव्यै नमसां सद्यां मित्रदेवमित्रधेयन्नोऽस्तु अनुराधान् हविषा वर्धयन्तः शतञ्जीवीं सदस्यवीराः ओं भूहत्यपुरोक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सर्माङ्गं स्थण्डिलपरिविस्नाश्रोत्तम शान्तत्वं सह पुण्यावाचरुणि वृद्धिं ब्रह्मतो अभ्रन्तो कर्मरुद्धतां कर्मवृद्धिं ब्रह्मतो अभ्रन्तो कर्मरुद्धतां कर्मणा वृद्धिं ब्रह्मतो अभ्रन्तो कर्मरुद्धतां वृद्धिः समृद्धिः पुण्या समृद्धिः आपोहिष्ठामया भोस्थानमूर्जे ददातनां महेरणाय चक्षुषे योपशुभदमारदस्तस्य भार्य तेजनां कुशतिरिव मातरः तस्मावो सक्ष्याय जन्मधा आपो जनेधा जनः हिरण्यवर्णाः पावकायाः जातः कश्यपोजाः सुन्दरः अग्नीया गर्भं दद्रे विरूपास्तान् आपस्सग्गुस्यो न भवन्तु पवमानस्व अर्जुनः पवित्रेण विचर्षणिः यः पोता सपनातुमा पुनन्त मा देवजनाः पुनन्त मनवो धिया पुनन्त विश्वायुवः जातवेदः पवित्रवते पवित्रेण पुनाहिमा शुक्रेण देवदिद्यते अग्ने कृत्वा खलुगुम्रणु येन देवाः पवित्रेण आत्मानं पुनते सुधा तेन सहस्रधारेण पावमान्यः पुनन्त मां प्राजापत्यं पवित्रं यतोऽद्यामुखं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्सुनीति सहमाप्नातु सोमस्तस्यावरुणः समीच्याः यमो राजाः प्रवणाभिः पुनात्मा जातवेदमोर्जयन्द्वाप्नातु तच्छंयोरावृणीमहे गातं यज्ञाय गातं यज्ञपदे दैवीः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं शन्नो अस्तद्यपदेः शञ्चतुष्पदे ओम शांति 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 प्राच्याहान्ति देवार्तुजा मार्जयन्तां दक्षिणाजान्ति स्मासाः पितरा मार्जयन्तां प्रदेच्याहान्ति शीघ्राः पशुवा मार्जयन्तां उदीहेच्छान्तिश्चापवोषधया वनस्पतयः मार्जयन्तां ऊर्ध्वायाः यज्ञस्संवत्सरो यज्ञवदन्मार्जयन्ताम् अथो धराधरे नागेभ्यो मार्जयन्तां वास्तोःस्पदे प्रजानि हस्मान् स्वावेशो अनमेव भवानः यत्ते महे प्रजन्नाशस्वत्सन्ने दद्दपदे शञ्चतुष्पदे वास्तोः स्वदे शक्मया सदा ते सक्षीमहि तैरन्या गातमत्या आवह क्षेमोदय गेवरन्नो यूयं पातस्वस्तभिस्वदानः अमीवः वास्तोः स्वदे विश्वारूपाण्याभिषन्ने सखासि सेवयेदनः अनोरणीयान् महतो महीयानात्मा गुहायां नितोऽस्यन्तोः तमः कथं वसति वीतशोको धातुप्रसादान् महिमानुमीशं वर्णान्माय सक्षणान् पुनः समर्पयामि वर्णान्माय सक्षणादास्थानं प्रेषयामि शोभनार्थं क्षेमाय पुनरागमनाय च
सर्वदेवतापूजां च करिष्ये। ओम शन्नो धत्तां तपसोर्जर्तां स्वयं भरग्रें चें ताय नागराजमावाहयामि शेषमावाहयामि अनन्तमावाहयामि। परिसरदेवताभ्यो नमः। इदमासनम् इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनं समर्पयामि। सर्वोपचारार्थम् अक्षतान् समर्पयामि। हरिः ओम स्वस्ति नो मीदां विश्वना भगः स्वस्ति देवेर्नर्वणः स्वस्ति पूषां सरोदातनः स्वस्ति द्यावाः पृथिवी सुचेतनाः स्वस्येः वायुं बभ्रामहे सोमं स्वस्ति भुवनस्य अस्पतिः बृहस्पतिं सर्वगणं स्वस्येः स्वस्ति आदित्यासो मुन्दनः विश्वेः देवानोः अद्य स्वस्तेः वैश्वानरो वसुरग्निः स्वस्तेः देवाः वन्त्रिभुवः स्वस्तेः स्वस्ति नोः रुद्रः पात्वं वसः स्वस्ति मित्रावरणा स्वस्ति वध्ये रेवती स्वस्ति न इंद्रश्च अग्निश्च स्वस्ति नोः इते कृधि स्वस्ति बन्धामुनितरेम सूर्या चन्द्रमसामिव पुनर्थदाघ्नदा जानता संगमे महि स्वस्ति नन्तार्क्षमरिष्ठनेमिं महद्भूतं वायसं देवतानाम् असुरघ्नमिन्द्रसकं समत्सो बृहद्यसो नावुवारुहेम अम्होमुचा माङ्गिरा सञ्जयञ्च स्वस्त्याः त्रेयं मनसा जदाक्षं प्रेतपानिशरणं प्रपद्ये स्वस्तं बाधेष्वभयन्नोऽस्तु शुभगं शुभम्।
सायकोत्सर्माङ्गम् आघार होम कर्म ऋष्ये ओम ये तोन्विन्द्रं स्वाहां शुद्धं शुद्धेन साम्नाः शुद्धैरक्तैर्वाह रुद्धांशं शुद्धाशीर्वाहान्मुक्तु मयि देवा द्रविणमाजन्तां मय्याशीरस्तमयि देवहूति देव्या होता रामचन्द्रपूर्वेरिक्तास्यां धर्मासुवीराः मह्यी जन्तुम्यान् हव्यागोति सत्यामनु सौम्यास्तु ये नामानिगाहं गतमर्चनाहं विश्वे देवासो अधिवोचतामि दैवीः षडर्वीरणक्नोत विश्वे देवासहवीर्यध्वं महाः स्मय प्रिया मातनो बिर्मानसामस्वेति सोमराजन् उद्भन्यमानमस्यामेध्यावाप्मानं भजमानसन्तु दिवानसन्तप्रदक्षच्छन्नामाता पृथिवीतोकसादा जातवेदभुवनश्रेतैः अग्निमश्रद्धा दिव्यवागं शमे गर्भाजनन्व्यां यो भूः घृतः प्रतीको घृतयो निरग्नि घृतैः समिद्धोग्रमस्यान्नं घृतः पुषस्वासता भवन्तगतं भवन् श्रियायुक्षदेवान् उपावरोह जातवेदः पुनस्तं देवेभ्यो हव्यं वनप्रजानन् आयुप्रजागमस्मास्रोदीति अनुद्रोणे अग्नः जाहि विदे गृणानो विदाते निहोता सुऋषि ऐतेन मन्यस्वा अनुमतेन मन्यस्वा सरस्तेन मन्यस्वा देवसवितः प्रसवा ब्रह्मजज्ञासाधिमेनावः सबुद्ध्यामास्विष्टा सस्यानुमतस्यवः ओं भू ब्रह्माण्डमावाहयामि ओं भू प्रजातिमावाहयामि ओं स्वपितामहमावाहयामि ओं भूर्भुवस्व हिरण्यगर्भमावाहयामि ब्रह्मणेन मायतमासनं सोमोधेनुं सोमर्वन्तमासं सोमो वीरं कर्मणि ददातु साधन्यमित्थकं सभेयं पितृश्रवणं ददातस्मै ओं भू सोमावाहयामि ओं भूरज्ञाङ्गमावाहयामि ओं स्व इन्दुमावाहयामि ओं भूर्भुवस्वश्चन्द्रमावाहयामि सोमस्वेदमासनं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावधेतन्नागसविशेषमानोऽस्तु सप्तर्षीनागं सुधामन्त्रलोकस्तत्रयं यज्ञं यजमांशदेहि ओं प्रोक्ष सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावधेतन्नागसविशेषमानोऽस्तु सप्तर्षीनागं सुधामन्त्रलोकस्तत्रयं यज्ञं यजमांशदेहि ओं प्रोक्ष पात्रादामाधाय पवित्रेः स्थ वैष्णव्ये स्थ अग्नेः स्थ वायुभूत विष्णोर्मनसा भूते स्थ यज्ञस्य पावने स्तः पवित्रेः स्थ वैष्णव्यो देवसवितस्वप्ना त्वच्छिद्रेण पवित्रेण सूर्यस्य रश्मिरापो देवीरग्रे भोऽग्रे भोऽग्रिं यज्ञं नेताग्रे यज्ञमतिं दत्त स्मानिन्द्रोणित्व उत्तरतूर्ये यूजमिन्द्रं निद्धं तूर्ये प्रोक्षितास्ता विष्णवे नमः विष्णोऽस्तु पोसि दक्षिणता विष्णोऽस्तु पोसि पश्चिमस्थो दत्तां दिवेभ्यः विष्णोऽस्तु पोसि कृतासि घृतासि तारणासि वानस्पत्य देवेभ्यः सन्दस्व ब्रह्मणेष्यामि यजमानवातं यच्छा प्रणयज्ञं देवतावर्धयतन्नागसविष्टे यजमानोऽस्तु सप्तर्षीनागं सुतां मन्त्रलोकस्तत्रयं यज्ञं यजमांशदेहि ओं प्रणय सोमावः प्रणेष्यामि यजमानवातं यच्छा प्रणयज्ञं देवतावर्धयतन्नागसविष्टे यजमानोऽस्तु सप्तर्षीनागं सुतां मन्त्रलोकस्तत्रयं यज्ञं यजमांशदेहि ओं प्रणय दक्षप्रदो ब्राह्मीण तीर्थेन प्रसादमावाहयामि ब्रह्माण्डमावाहयामि इन्द्रमावाहयामग्निमावाहयामि सोममावाहयामग्निमावाहयामि सोममावाहयामग्नि सोममावाहयामि ब्रह्माण्डमावाहयामि इन्द्रमावाहयामि सोनावाहयामि मर्दमावाहयामि रुद्राणावाहयामि औपस्पृश्य ओं श्री महाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि विष्णुमावाहयामि भूषणमावाहयामि कक्षमावाहयामि कक्षदेव सोमावाहयामि उपासने यज्ञमावाहयामि यज्ञदेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आजवागे प्रजापते ष्टनपामि इन्द्राय ष्टनपामि अग्ने ष्टनपामि सोमाय ष्टनपामि अग्ने ष्टनपामि सोमाय ष्टनपामि अग्निशोमाभ्यां ष्टनपामि प्रजापते ष्टनपामि ब्रह्मणे ष्टनपामि इन्द्राय ष्टनपामि वसुभ्यः ष्टनपामि मरुद्भ्यः ष्टनपामि रुद्रेभ्यः ष्टनपामि अवोपस्पृश्य ओं श्री महाविष्णवे ष्टनपामि मित्राय ष्टनपामि वरुणाय ष्टनपामि आदित्येभ्यः ष्टनपामि अस्यभ्यः ष्टनपामि पूष्णे ष्टनपामि कक्षाय ष्टनपामि कक्षदे सोमाय ष्टनपामि उपासने यज्ञाय ष्टनपामि यज्ञदेश्वेभ्यो देवेभ्यः ष्टनपामि सर्वदेवेभ्यः ष्टनपामि आज्यं त्रिपतिश्रयामि चरुं त्रिपतिश्रयामि अग्ने ज्योतिषि समिधसस्वाहा अमृतमस्वारुणमसि अन्तर्दं रक्षो अन्तर्धारातयः प्रत्यष्टरक्ष प्रत्यष्टारातयः चिक्वैस्वाप्ना त्वच्छिद्रेण सूर्यसरस्वती स्वाहा सूर्यसरस्वती स्वाहा देवस्ता सुविदाप्ना त्वच्छिद्रेण पवित्रेण वसोत् सूर्यसरस्वती स्वाहा मूलाग्राभ्यङ्गस्पर्शेत्वा अध्यक्षा संत्वेकाचा वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः सोमाय नमः अग्ने नमः जातवेदसे नमः सहोदसे नमः वीरप्रसे नमः पंक्तिराजसे नमः विसर्पणे नमः वैश्वानराय नमः अग्निपुरुषाय नमः
ऐतेन मन्यस्व अनुमतेन मन्यस्व सरस्तेन मन्यस्व देवसहित प्रसव श्रेष्ठ शतसहस्राः नितमक्षमानया अन्यद्मा आत्मा जात वेदस्तेनेध्वसवद्धे वद्धे चेत्वद्धे च अस्मान् प्रजया पशुब्रह्मोत्सेनान्नाद्येन समेदया अस्मिन् औपासनाग्निं ब्रह्मन् समुद्धम् आदास्याधस्वा समेदे स्वाहा वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा निरुत्यादेशानान्तम् इन्द्राय स्वाहा अग्ने स्वाहा सोमाय स्वाहा अग्निशमाभ्याः स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपस्पृश्य ओं श्री महाविष्णवे स्वाहा बृहस्पते स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा शिभ्याय स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षे सोमाय स्वाहा औपासने यज्ञाय स्वाहा यज्ञदिष्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा स्वाहा ओं भो स्वाहा ओं सो स्वाहा ओं भूर्भुवः स्वः स्वाहा ऐतेन मग्गस्थाः हनुमतेन मग्गस्थाः ओं भूतिपुरोक्तायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्म अंगम मान्ते सर्वनाथ प्रायश्चात्तम् अतो देवादि वैष्णवं होष्ये ऐतेन मन्यस्व हनुमतेन मन्यस्व सरस्तेन मन्यस्व देवहेतः प्रसव ओं मतो देवाः मन्त्रदो विष्णुचक्रमे पृथिव्या सप्तधां विस्वाहा इदं विष्णुचक्रमे त्रेधानि देवनं समूढमस्वागं सुरे स्वाहा त्रीणिपदा विचक्रमे विष्णुगोपादाभ्यादो धर्मान् धारयन् स्वाहा विष्णोः कर्माणि पश्येदोः वृदानुस्वेन्द्रस्य जसखा स्वाहा तद्विष्णोः परमं पदं सदा प्रसन् सूर्यः दिवि वचक्षरादग् स्वाहा तद्विप्रासो विनिवोजाध्रुवां दस्मिन्ते विष्णोरुत्तरं पदग् स्वाहा ओं भू स्वाहा ओं भो स्वाहा ओं सो स्वाहा ओं भूर्भुवः स्वः स्वाहा ऐतेन मग्गस्थाः हनुमतेन मग्गस्थाः सरस्वतेन मग्गस्थाः दिवसहितः प्रासावीः దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొకాలు చూచేరొకరొకరు కన్నుల నిద్దురదీరా గగ్గన మేలుకొని ఉన్నతి మొకాలు చూచేరొకరొకరు పన్నీరందియరే పావడలు నందియరే పన్నీరందియరే పావడలు నందియరే గన్నన కాళాంజి దగ్గర బట్టరే దేవుడు దేవియునదే తెరదీయరే పూల దండలు తీసి పువ్వులీయరే నగవులు నగుకొంటా నంటునలే కూచుండి పొగి కురులు దిద్దేరు ఒకరొకరు నగవులు నగుకుంటా నంటున లేచి కూచుండి పొగి కురులు దిద్దేరు ఒకరొకరు గగన
ऋतस्मृते पूर्णं शास्त्रकल्लोलसङ्कलं विष्णुभक्तिदकं शुद्धं वन्दे श्रीमहनोर्णवम् अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्या परिशक्त्या भ्रियमाणस्य महाजलौघस्य मध्ये परिभ्रमणानाम् अनेककोटिब्रह्माण्डानां जगतमे पृथिव्यक्तेजवायुवाकाशाहङ्कारमदव्यक्ताख्य सप्तावर्णीरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्तिश्रीवराहकूर्मानन्दाष्टदिग्गजोपरि प्रतिष्ठितानाम् अतल वितल सुतल नितल प्रतल महातल सातल तलातल सप्तपातालोकानां भागे भूलोक भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य मधो महानालायमानस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्य अष्टदिग्दण्डे सुण्डादण्डोत्तम्बिते अमरावती तेजोवती संयमनी रक्षोवती सिन्धुमती गन्धवत्यलकावती यशोवती इत्यष्टदेवपुरी विराजिते इन्द्राग्निर्देवरणकुबेरीषाढाख्य अष्टलोकपालकपरिपालिते लोकालोकचलवलयिते लवणेक्षुसुरा सर्पितधिक्षीरशुद्धोदकाख्य सप्तार्णवपरिवृते जम्बूचक्रौञ्च सागसान्मलिपुष्कराकाख्य सप्तद्वीपद्वीपते माहेन्द्रदृक्तमविन्द्यपदयात्राख्य सप्तकुलपर्वतविराजिते भारतकिंपुरुषहारीलावृतभद्राश्वकेतो कमालकरमणक कुर्वर्षाख्य नववर्षाणां मध्ये भरतवर्षे महासरोवराकार 50 योजना विस्तीर्ण भूमंडले लक्षयोजन विस्तीर्ण जम्बोद्वीपे दंडकारण्ये प्रजापति क्षेत्रे कर्मभूमौ अवंति कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे श्री आदिवराह क्षेत्रे मम अनेक जन्मसु इह जन्मनि च एतक्षणपर्यन्तं बाल्य यौवन कौमार वार्धकेषु रहसि प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुरितक्षयार्थं दशपूर्वेषां दशापरेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहितधामा संघातप कालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तले सूर्यमण्डलपर्यन्तं कृतराशेर्वसहस्रावसाने एकैकतिरापकर्षणक्रमेण सर्वनाशमितकाले श्रीहरिलोके निवासिद्ध्यर्थं त्रिगुणीकृत अग्निष्टोम अतिराप्ताप्तोर्याम शान्तवनवाजपेयपौण्डरीकाश्वमेधादि शतकृत पुण्यफलार्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्येषु सालोक्य सारूप्य सामीप्य सायुज्य चतुर्विधमोक्षप्रसिद्ध्यर्थं परव्यूह अन्तर्यामि अर्चावतार स्वरूपरोणैः भृग्वादिभिर्मन्वादिभिर्दिव्यवशिष्टादियुक्तग्रह कन्यादानकल्पोक्त कन्यादान महादानं करिष्ये। अस्य श्रीमदादि नारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याण गुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रगरापद्माङ्कित कोटिसूर्यप्रकाशकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस आगमोक्तप्रकारेण आङ्गीरस बारहस्पत्य भारद्वाज त्रयार्षीय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य परव्योः अन्तर्यामि अर्चावतार रूपस्य श्रीमहाविष्णु परब्रह्मणोर्नप्त्रे आङ्गीरस बारहस्पत्य भारद्वाज त्रयार्षीय प्रवरान्वित भारत गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशादि उत्पत्तिस्थितिलय कारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गीरस बारहस्पत्य भारद्वाज त्रयार्षीय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवतागण निकुट मकुट मणिगण विजृंभित पादारविन्दस्य श्रीमहाविष्णोः आदिनारायणशर्मणः पुत्राय आङ्गीरस बारहस्पत्य भारद्वाज त्रयार्षीय प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरण भूषिताय कौस्तुभालंकृताय दिव्य पीतांबरधराय
నిజావతారాయ స్వర్ణగరుడవాహనారూఢాయ అచింత్య దివ్యాద్భుత నిత్యయవన స్వభావల తేజోరత్నాకరాయ అఖిల శాఖాధ్యాయినో శ్రవణ నక్షత్రే మకర్రాసు శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వరాయ ఋగ్యజుస్సామధర్మణ సకల వేదాధ్యాయినీం భార్గవచ్చవనాప్నువాన ఔర్వవైదుల పంచార్షే ప్రరాణిత భార్గవసగోత్రోద్భవీం సర్వాలంకారవతీం సర్వాంగన సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణు వక్ష నివాసినీం అనంతగుణాత్మికాం భృగో సంకల్పతనయాం భార్గవీం ఉత్తరఫల్గునీ నక్షత్రే కన్యారాసు జాతాయాం శ్రీ శ్రీదేవి నామ్నీం ఇమాం కన్యాం రుణీత్వమే దాస్యామి ఋగ్యజుస్సామధర్మణ సకల వేదాధ్యాయినీం కాశ్యప ఆవత్సార నైధ్రువ త్రయార్షే ప్రరాన్విత కాశ్యపసగోత్రోద్భవీం సర్వాలంకారవతీం సర్వాంగనా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం కశ్యప ప్రజాపతేః సంకల్పతనయాం కాశ్యపీం రేవతీ నక్షత్రే మీనరాసు జాతాయాం శ్రీ భూదేవి నామ్ని ఇమాం కన్యాం రుణీద్వమే దాస్యామి కన్యాం కనక సంపన్నాం కనకాభరణేరుతాం దాస్యాం విష్ణువే తుభ్యం బ్రహ్మలోకం జిగీర్షయా సాలంకృతాం మాం సాధ్వీం సుశీలాయ సుమేధసే ప్రేతోహం ప్రేక్షామి సర్వకామ్యార్థసిద్ధయే విశ్వంభరా విశ్వరూప సాద్గుణ్య సర్వదేవతాః ఇమాం కన్యాం ప్రదాస్యామి ప్రీణాతు కమలాపతి కన్యాదానసుమూర్తోస్తి భవంతో మహాంతో న గృహ్ణంతు సుముహూర్తోస్తు.
भुवनत्रयं श्रिये जातश्रियानिर्याय श्रियं वयो चतुर्भ्यो दाति श्रियंबसानामृतत्तमाजन् भवन्ति सत्या समिदां दद्रौः माङ्गल्यदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु प्रजापतिस्त्वामकं राजा तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथ सीता सावित्री माङ्गल्यं वन्दनानेन लोकरक्षणहेतवे कण्ठे बद्धां शतये भुवन मेदिनी देवी वसुन्धरी स्यादुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मणः भूदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु ऐदेन्मन्यस्वानुदेन्मन्यस्वासरस्तेन्मन्यस्वा देवतपस्वा अग्निरेतप्रथमो देवतानागंसोऽस्य प्रयामंशतमत्वाशात् राजावरणमन्यतामधेग्स्त्रीपत्रमहनुरधात् स्वाहा इमामग्निस्त्रायताङ्गारभत्यः प्रयामंशात् तदेकं राजावरणमन्यतामधेग्स्त्रीपत्रमहनुरधात् स्वाहा यमं मे वर्णस्य देहमद्वाचमुड्या त्वां वत्सराचके स्वाहा तत्त्वाजां ब्रह्मणा वन्दमानस्दाशाः स्तेजमानोभिर्भिः अहेडमानवर्णे हवोद्रहिं समानाय प्रमोषि स्वाहा तन्नाग्नेवर्णस्य विद्वान् देवसेडवयाशिष्टाः यजुष्ठावन्नितमस्सहजान विश्वाद्वेषागंसि प्रमुत्यत्स्वाहा तत्तन्नाग्नेमो भवति नेदस्यास्यावसोऽव्यष्टौ अवयक्ष्णवर्णमृणानो विहिमृडीगं सोऽनेधिः हयास्यासन्मनसायतः हयासन् हव्यमूचे यानो देहि वेजग् स्वाहा भूस्वाहा ओं भो स्वाहा ओं सो स्वाहा ओं भूर्भो स्व स्वाहा ऐते नमगस्थाः नमते नमगस्थाः सरस्ते नमगस्थाः देवसवितः प्रासावीः ओं भूवतिपुरक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमं होष्ये ऐतेन मन्यस्वा नमतेन मन्यस्वा सरस्तेन मन्यस्वा देवसवितः प्रसवा इमां लाजान्ते आज्यमभिगार्याम् राजानाउपामि समृद्धिकरणान् मम तुभ्यं सदग्निरणमन्यताम्
यन्नार्यब्रूते अग्नौ लाजानवन्ति दीर्घायुरस्तरेपतिरेधन्तां ज्ञातयो मम स्वाहा उदाजुषा स्वायुषो दोहितेनागुमृधेनोत्तर्जन्यस्य पुष्पेणोदस्थामृतागुम्हनो विश्वावदत्वया भुजं धारावदन्यायव अतिगाहे महेद्दिशः इमां लाजानावामि समृद्धिकरणान् मम तुभ्यन्तु संवरणां सदग्निरणमन्यतां यन्नादे अग्नानवन्ति दीर्घायुरस्तरेपतिरेधन्तां मम स्वाहा उदायुषा स्वायुषो दोषेनागुमृधेनोत्तर्जन्यस्य पुष्पेण दस्थामृतागुम्हनो विश्वावदत्वया विजं धारावदन्यायव अतिगाहे महेद्दिशः इमां लाजानहवामि समृद्धिकरणान् मम तुभ्यन्तु संवरणां सदग्निरणमन्यतां यन्नार्यब्रूते अग्नौ लाजानवन्ति दीर्घायुरस्तरेपतिरेधन्तां ज्ञातयो मम स्वाहा उदाजुषा स्वायुषो दोषेनागुमृधेनोत्तर्जन्यस्य पुष्पेण दस्थामृतागुम्हनो विश्वावदत्वया विजं धारावदन्यायव अतिगाहे महेद्दिशः स्वाहा स्वाहा ओम स्वाहा ओम भूर्भुवः स्वाहा ऐते नमः स्वाहा नमते स्वाहा देवसवितः प्रासाभिः ओम भूवति पुरोक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं राजहोमान्ते सर्वमन्त्रवर्यातनात् तप्राश्चात् थमतो देवाय वैष्णवं होष्ये तेन मन्यस्वा सरस्तेन मन्यस्वा देवसवितः प्रसवां ओम मतो देवाः मन्त्रदा विष्णुचक्रमे दिव्या सप्तां विस्वाहा इदं विष्णुचक्रमे त्रयधानदेवं समूढमस्वां श्रे स्वाहा त्रीणि पदाब्जक्रमे विष्णुगोपादाभ्यातधर्मान् धारयन् स्वाहा विष्णोः कर्माणि सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन् सूर्यः दिवि वचक्षुरादग् स्वाहा तद्यप्रासवन्यवोजार्ध्रवागं दत्सविन्दते विष्णोर्जत्रं पदग् स्वाहा ओम भू स्वाहा ओम भो स्वाहा ओम स्व स्वाहा ओम भूर्भो स्व स्वाहा ऐते नमः स्थाः नमते नमः स्थाः सरस्ते नमः स्थाः देवसवितः प्रासाभिः ओम भूवति पुरोक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं कर्मसाफलयुक्तं परिष्टात् तन्त्रं करिष्ये ऐतेन मन्यस्वा नमतेन मन्यस्वा सरस्तेन मन्यस्वा देवसवितः प्रसवा यदस्सकर्मणोत्तिरिदमिद्यान्यूनमहाकर्मग्निष्ठष्टार्थं करोतु स्वाहा अग्नेः सुष्ठकृते सुताहुतो तेनां कामानां समुद्रत्रे स्वाहा अग्नेः स्वाहा अग्नेन्नादाय स्वाहा अग्नेन्नपदे स्वाहा प्रजापतये स्वाहा इंद्राय स्वाहा देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादृष्टं सर्वत्रैवाणाष्टं देवत्मूष्मै स्वाहा अग्नेः सुष्ठकृते स्वाहा वास्तुपदे नमः वास्तुपदये स्वाहा यन्मात्रम् इन्दाभूदग्निस्तत्तनराः जातवेदाभिचित् स्वाहा पुनरग्निश्चक्षुरात् पुनेन्द्र बृहस्पति पुनर्म्याश्व्यां चक्षात् मुक्षो स्वाहा इष्टेभ्यः स्वाहा श्रेष्ठेभ्यः स्वाहा बेजन्दृष्टे स्वाहा निष्कृत्यै स्वाहा देवराध्यै स्वाहा देवेभ्यः स्वाहा तनूभ्यः स्वाहा वृद्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा आश्रावितमत्याश्रावितं वषट्कृतमत्यनोक्तं यज्ञे अतिरिक्तं कर्मण क्षेनमग्नः पर्वाणि प्रतिनिधिकल्पयन् स्वाहा स्वाहा स्तनेन्द्रोर्धस्वास्तन पूषाश्वेदाः तस्नस्ताक्षरिष्टिमिस्न बृहस्पतिदातु स्वाहा शरीदेमे स्वाहा समितेजस्तेजमेदे स्वाहा यमस्देव्योर्मे बाय स्वाहा सूर्यस्देमे चक्षुर्मे बाय स्वाहा सोमस्देमे चित्तमे बाय स्वाहा वायोर्धिमे प्राणान्मे बाय स्वाहा ब्रह्मणोधिमे बुद्धिमे बाय स्वाहा सप्तते अग्नि समित सप्तैपा सप्तर्षे सप्ताम प्रियाणि सप्तहो सप्तात्वा निरावृण स्वागतेन स्वाहा अग्निर्भुक्तं वेदिर्भुक्तं देवर्भुक्तं बुद्धिर्भुक्तं वनस्पतिगन्धर्वाशिष्य भुक्तम् अग्निर्जीर्णं वेदजीर्णं द्यौर्जीर्णं पृथिवीजीर्णं वोषध वनस्पतिगन्धर्वा शेषजीर्णग् स्वाहा समन्तां भवशाउतेन समादित्यै वसुभिः सम्मरुद्भिः समिन्द्रेण विश्वेभिर्देवेभिरन्तां दिव्यं नभो गच्छति यत् स्वाहा सप्तते अग्ने समितः सप्तैपा सप्तश सप्ताव प्रियाणि सप्तहोत्रा सप्तात्वा सप्तयोनिरावृणस्वागतेन स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो देवस्त्रिपदो पृथ्वीस्त्रिपदो ब्रह्माद्यास्त्रिप्यन्तां पोषदस्त्रिप्यन्तां यदक्षप्रदा महाप्रदा महासाक्ष्यमस्त्रिप्यन्ताम् ऐतेन मग्रस्ताः नमतेन मग्रस्ताः सरस्तेन मग्रस्ताः देशवितपासाभिः पवित्रमस पवित्रं मे भूयात् स्वाहा पूर्णमसि पूर्णं मे भूयात् स्वाहा चेष्टाः प्राचाः देवार्चमाद्यन्तां
मार्जयन्तां प्रदीचाहान्तरिग्रहा पशवः मार्जयन्तां प्रदीहीचान्दृशा भोषदेवनस्पदे मार्जयन्तां बुद्धायाम् यज्ञसंवत्सरो यज्ञपतिर्मार्जयन्ताम् अथोरात्रे नागेभ्यो मार्जयन्तां दक्षिणतः परदेपनया पश्चिमतः परदेपनया उत्तरतः परदेपनया दक्षिणतः विष्णुः सरसि पश्चिमतः विष्णुः सरसि प्राच्यां विष्णुः सरसि सर्वान् समूष्य ग्रन्थिं विसृज्य अद्भिः प्रोक्ष्य आप्यायन्त्वामिति जुहोति आप्यायन्त्वामापवोषधयो मरुदां वृषधयश्च दिवं गच्छ ततो न वृष्टिमेरय स्वाहा शुद्ध्यन्तां देवसदनं भूतिस्माते लभते नित्यगं सर्वयज्ञकृतिं भवेत् अग्निमारुतयोद्भूतिः आदित्यः सोमो नमः त्र्यायुषं जमदग्नेः कश्यपस्य त्र्यायुषं तद्देवानां त्र्यायुषं तन्मेऽस्तु त्र्यायुषं दीर्घायुत्वाज बलाज शताज शतं च वर्षे त्र्यायुषम् आपोहिष्ठा मयो भोस्तानवोर्जेतदातना महेरणाय चक्षुषे योपश्रुतमोरसत्यभागेतेनः कुशतीरिव मातरः तस्माहरङ्गमावोय शिक्षयाय जन्मदा आपो जनयधाजनः दीर्घायुत्वाज बलाज शताज शतं च वर्षे त्र्यायुषम् आपोहिष्ठा मयो भोस्तानवोर्जेतदातना महेरणाय चक्षुषे योपश्रुतमोरसत्यभागेतेनः कुशतीरिव मातरः तस्माहरङ्गमावोय शिक्षयाय जन्मदा आपो जनयधाजनः यस्येज्ञे तेजस्विनाहं तेजस्वी भूयासमस्येज्ञे वर्चस्विनाहं वर्चस्वी भूयासमस्येज्ञे हरस्ते भूयासं मयि मेधां मयि प्रजां मयि अग्निस्तेजो दातु मयि मेधां मयि प्रजां मयि इन्द्रियेन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्योद्भ्राजो दातु जोक्षसूर्यं दृशे अवदगान् मातोर्नवात् विभ्राजमानस्य समध्या समार्षभोरोहिताक्षसूर्य उपसन्मनसा पुनातु मन्त्रहीनं क्रियाहीनं भक्तेन मुदासना कायेन वाचां सेन्द्रियाध्यात्मनः उपदिष्टवात् परं यत्तकम्बरस्मै श्रीमन्नारायणाय समर्पयामि ब्रह्मणे नमः सोमाय नमः यथास्थानं प्रवेशयामि अग्निपुरुषाय नमः अग्निभारं निवेदयामि अग्निपुरुषाय नमः सर्वं श्रीभूनीलासमे श्रीनिवासार्पणमस्तु।
పెళ్లి కూతురు కొంత పెడలి నవ్వినే పెళ్లి కూతురు పేరుల ముత్యాల మెడ పెళ్లి కూతురు పేరంటాళ్ళ నడిమి పెళ్లి కూతురు పేరంటాళ్ళ నడిమి పెళ్లి కూతురు విపు పేరు పుచ్చ సిగ్గుబడి పెళ్లి కూతురు పేరంటాళ్ళ నడిమి పెళ్లి కూతురు విపు పేరు కుచ్చ సిగ్గుబడి పెళ్లి కూతురు పిడికిట తలంబ్రా పెళ్లి కూతురు కొంత పెడమరలి నవ్వినే పెళ్లి కూతురు పెళ్లి కూతురు